Hayır, hayır. ओम तावेता भगवती तदिकारा स्त्री दश तव सर्वनिरकित मासुरव्यतं देवी सस्वं परदारितं तयस्मकं वरो दत्तं यथासु वस्तुगीताखिल भवतां नाशयिष्यामि तत्क्षणात् परमापद इति कृतमतं देवा हिमवन्तं जगुस्तत्र ततो देवी विष्णुमयं देववाच नमो देवी महादेव्यै शिवाय सत्यं नमः। नमः प्रकृति भद्राय नियता प्रार्थना रुद्राय नमः नित्याय गौरीदाय नमः नमः जगन्नाथे जयतन रूपेण सुधाय सततं नमः कल्याणाय भक्तां भुजय सिद्धते नमो नमो नमः नरितं लक्ष्मी सर्वणे तो नमो नमः दुर्गायं दुर्गपाराय साराय सर्गाय कटिनदेव कृष्णाय दुर्गाय सततं नमः आदि सौम्य तिरोद्राय नतस्मत्ते नमो नमः नमो जगत्पतिताय देवी कृते नमो नमः यादेवी सर्वभूतेषु विष्णुमाय इति सदिता नमः तस्य नमः तस्य नमः तस्य नमो नमः यादेवी सर्वभूतेषु चेतने विधीयते नमः तस्य नमः तस्य नमः तस्य नमो नमः यादेवी सर्वभूतेषु बुद्धिरूपेण सहिता नमः तस्य नमः तस्य नमः तस्य नमो नमः यादेवी सर्वभूतेषु निन्द्रारूपेण सहिता नमः तस्य नमः तस्य नमः तस्य नमो नमः यादेवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमः तस्य नमः तस्य नमः तस्य नमो नमः यादेवी सर्वभूतेषु छायारूपेण संस्थिता नमः तस्य नमः तस्य नमः तस्य नमो नमः यादेवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमः तस्य नमः तस्य नमः तस्य नमो नमः यादेवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमः तस्य नमः तस्य नमः तस्य नमो नमः यादेवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमः तस्य नमः तस्य नमः तस्य नमो नमः यादेवी सर्वभूतेषु जातिरूपेण संस्थिता नमः तस्य नमः तस्य नमः तस्य नमो नमः यादेवी सर्वभूतेषु लज्जारूपेण संस्थिता नमः तस्य नमः तस्य नमः तस्य नमो नमः यादेवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमः तस्य नमः तस्य नमः तस्य नमो नमः यादेवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमः तस्य नमः तस्य नमः तस्य नमो नमः यादेवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमः तस्य नमः तस्य नमः तस्य नमो नमः यादेवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमः तस्य नमः तस्य नमः तस्य नमो नमः यादेवी सर्वभूतेषु तृप्तिरूपेण संस्थिता नमः तस्य नमः तस्य नमः तस्य नमो नमः यादेवी सर्वभूतेषु स्मृतिरूपेण।